वेलकम टू ईपीजी पाठशाला ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरण सिद्धांत लघुमञ्जूषायां सुबर्धवादे चतुर्थी प्रकरणे गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायामनध्वनि इति सूत्रं तादर्ध्ये चतुर्थी वाच्या इति वार्तिकञ्च पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ इति सूत्रं पूर्वं पाठितम्। अद्य अस्य सूत्रस्य प्रत्याख्यानप्रकारः पाठ्यते। द्वितीयः अंशः तादर्ध्ये चतुर्थी वाच्या इति वार्तिकं पाठयामि। तृतीयः अंशः तादर्ध्ये तत्र चतुर्थी समासः कथम् अन्योन्याश्रयदोषः भवति किल इति शङ्कायां तस्य परिहारः। ततः कारणवाचकात् तृतीयैव भवति इति विचारः। अन्तिमः अंशः तादर्ध्ये इत्यत्र अर्धशब्दः निवृत्तिवचनोऽपि इति। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः गत्यर्थकर्मणि इति सूत्रेण कर्मण्येव द्वितीया चतुर्थ्योः विधानेन तयोः कर्मैव अर्थः इति सूत्रकारस्य मतम्। एतत् सूत्रं मास्तु प्रकारान्तरेण द्वितीयायाः चतुर्थी विभक्तेश्च सिद्धत्वात् इदं सूत्रं मास्तुविति प्रत्याख्यातं भाष्ये। तादर्ध्ये चतुर्थी वाच्या इति वार्तिकम्। तादर्ध्यं नाम उपकार्योपकारकभावः सम्बन्धः। उपकारकत्वं क्वचित् साक्षात् क्वचित् परम्परया। उदाहरणं मुक्तये हरिं भजति तादर्ध्यचतुर्थी इति प्राचीनानाम् अभिप्रायः। क्रिययायमभिप्रैति तेनैव अत्र कारकचतुर्थी सिध्यति अर्थात् सम्प्रदानसंज्ञा चतुर्थी विभक्तिः सिध्यति इति नवीनानां मतम्। तादर्ध्यं तस्मै इदं तदर्थम् इति चतुर्थी समासे अन्योन्याश्रयः दोषः भवति किल इति शङ्का कृता। तस्याः परिहारः उपपाद्यते। तस्यायं तदर्थः इति एवं रीत्या तत्र दोषवारणाय उपायः मुक्तः। कार्यवाचकात् चतुर्थी विभक्तिः कारणवाचकात् हेतौ इति तृतीया कुतो न भवति योपायदारु इति विचारः। तादर्ध्यम् इत्यत्र अर्धशब्दः निवृत्तिवचनोऽपि इति तस्यांशस्य विचारः प्रवर्तते। वस्तुतस्तु तादर्ध्यचतुर्थीस्थले सर्वत्र उपकार्योपकारकभावसम्बन्ध एव इति नवीनानां मतं प्रस्तोष्यते। गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायामनध्वनि इति सूत्रं पूर्वं पाठितं। तस्य उदाहरणं ग्रामं गच्छति तत्र गमनानुकूलव्यापारजन्यं यत्फलम् इत्युक्तौ संयोगात्मकं फलं तदाश्रयत्वेन ग्रामस्य कर्मसंज्ञा। इदानीं गत्यर्थनिरूपितं यत् कर्म तस्य द्वितीया विभक्तिः विधीयते एवं चतुर्थी विभक्तिश्च। अतः ग्रामं गच्छति ग्रामाय गच्छति इति रूपद्वयं सिध्यति। अत्र कर्मणः द्वितीया एवं चतुर्थी विभक्तिः
उभयं विधीयते अतः द्वितीयायाः चतुर्थ्याश्च कर्मैव अर्थः एवञ्च ग्रामं गच्छति तत्र यथा ग्रामकर्मकं गमनं तद्वत् ग्रामाय गच्छति तत्रापि ग्रामकर्मकं गमनं इति दीक्षितादीनाम् अभिप्रायः तत्र एतच्च सूत्रमतम् इत्युक्त्वा भाष्ये तु इति ग्रन्थः प्रवृत्तः तेन सूत्रप्रत्याख्यानप्रकारः प्रदर्शितः यथा भाष्यम् इदानीम् अत्र पाठ्यते सूत्रे अनध्वनि नाम अध्वनः निषेधः चेष्टायाम् अनध्वनि इति स्वं रूपं शब्दस्याशब्दसंज्ञा इति स्वरूपस्यैव ग्रहणम् अर्थात् अनध्वनि इत्युक्तौ अध्वशब्दस्यैव नाम आनुपूर्वीविशिष्टस्यैव ग्रहणं प्राप्नोति ग्रहणे प्राप्ते अध्वन्यर्थग्रहणम् अध्वनि अर्थग्रहणम् इति वार्तिकम् आरब्धम् तेन अध्वपर्यायशब्दाः ये वर्तन्ते तत्रापि चतुर्थ्याः प्रतिषेधः द्वितीया तु कर्मणि द्वितीया यथा पन्थानं गच्छति वेवधं गच्छति अत्र अध्ववाचकत्वेन चतुर्थ्याः प्राप्तिः नास्ति द्वितीया तावत् कर्मसंज्ञा कर्मणि द्वितीया ततः अन्यद्वार्तिकं वर्तते भाष्ये आस्थितप्रतिषेधश्च इति आस्थितः आक्रान्तः सन् यदा पन्थाः गम्यते तदा अनध्वनीति प्रतिषेधः इति आस्थितप्रतिषेधश्च इति यदा उत्पदेन पन्थाः आक्रमितुमिष्यते तदा चतुर्थी विभक्तिः भवत्येव कथं पदे गच्छति इति इदं सूत्रं मास्तु प्रकारान्तरेण द्वितीया विभक्तिः सिध्यति एवमेव चतुर्थी विभक्तिरपि सिध्यति इत्युक्त्वा भाष्ये एतत् सूत्रं प्रत्याख्यातम् कथं प्रत्याख्यातम् एकवारं भाष्यं परिशीलयामः तत्र भाष्ये किमर्थं पुनरिदमुच्यते अस्य सूत्रस्य आरम्भः कुतः इति प्रश्नः कृतः तस्य समाधानं किमुक्तं चतुर्थी यथा स्यात् इति समाधानमुक्तं ततः तदुत्तरं चतुर्थी यथा स्यात् इत्युक्तं किल तदुत्तरं किमुक्तं कर्मणि द्वितीया द्वितीया सिध्यति सम्प्रदाने चतुर्थी विभक्तिः सिध्यति उभयोः सिद्धत्वात् इदं सूत्रं मास्तु इति प्रत्याख्यातं कथम् अत्र चतुर्थी सिध्यति द्वितीया विभक्तिस्तावत् कर्मसंज्ञा वर्तते कर्तुरीप्सिततमं कर्म कर्मणि द्वितीया द्वितीया सिध्यति परन्तु चतुर्थी कथं सिध्यति इत्युक्तौ कर्मणायमभिप्रैति ससम्प्रदानं तस्य स्थाने पच्येशेते इत्यादौ अकर्मकस्थले सम्प्रदानसंज्ञा न सिध्यति कर्मणा इति वर्तते अतः वार्तिककृता किमुक्तं क्रियाग्रहणं कर्तव्यम् अर्थात् क्रियया यमभिप्रैति ससम्प्रदानम् इति न्यासः कृतः प्रकृते गमिक्रियया च असौ ग्रामम् अभिप्रैति कथम् अभिप्रैति इत्युक्तौ पच्येशेते इति उदाहरण उपपादनसन्दर्भे निरूपितं वर्तते सन्दर्शनं प्रार्थनायां व्यवसाये त्वनन्तरा
व्यवसायस्तदारम्भे साधनत्वाय कल्पते इति किल भाष्योक्तमेव कारिकारूपेण भर्तृहरिणा प्रदर्शितं वर्तते। अत्र ग्रामं याति यातेरेव आरम्भपर्यन्तम् अर्थः। यदा गमनस्य सन्दर्शनादीनाञ्च भेदः विवक्ष्यते तदा सन्दर्शनादिभिः क्रियाभिः आप्यमानत्वेन कर्मणा गमनेन अभिप्रेयमानस्य सम्प्रदानत्वात् चतुर्थी विभक्तिः। कुतः क्रियापि कृत्रिमं कर्म सन्दर्शनादयः क्रियाः ताभिः क्रियाभिः आप्यमानत्वेन गमनस्य कर्मत्वं क्रियापि कृत्रिमं कर्म तेन कर्मणा अभिप्रेयमानस्य सम्प्रदानत्वात् ग्रामस्य चतुर्थी विभक्तिः। एवञ्च क्रियया यमभिप्रैति इच्छनेनैव सम्प्रदानसंज्ञा सिध्यति कारकविभक्तेः सिद्धौ सत्याम्। पुनः गत्यर्थकर्मणि इति चतुर्थी विधानस्य आवश्यकता नास्ति। अत्र किमुक्तं भेदः विवक्ष्यते इति। यदा अभेदः विवक्ष्यते नाम भेदः न विवक्ष्यते सन्दर्शनादीनां तदा गमनस्य कर्मत्वं नास्ति ग्रामः कर्मैव भवति द्वितीया विभक्तिः। अर्थात् गमनस्य सन्दर्शनादीनाञ्च भेदविवक्षायां तदानीं तत्र सम्प्रदानसंज्ञा चतुर्थी विभक्तिः। यदा अभेदविवक्षा तदानीं कर्मसंज्ञैव। तत्र कुत्र भेदविवक्षा कुत्र अभेदविवक्षा इत्युक्तौ लौकिकप्रयोगानुसारेण इयं विवक्षा। एवञ्च सूत्रारम्भे सूत्रप्रत्याख्याने च ग्रामं गच्छति ग्रामाय गच्छति प्रयोगद्वयं सिध्यति अतः फलभेदः नास्ति। गत्यर्थकर्मणि चतुर्थी वा इति वक्तव्ये द्वितीयाग्रहणं किमर्थम् इति प्रश्नः। अर्थात् सूत्रप्रत्याख्यानप्रकारः स च एकः अंशः। इदानीं गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चतुर्थी वा इति भवतु तदभावपक्षे कर्मसंज्ञा द्वितीया विभक्तिः सिध्यति किल। इत्युक्तौ द्वितीयाग्रहणम् अपवादकर्तृकर्मणोरिति षष्ठी विषये कृद्योगेऽपि कर्तृकर्मणोः कृति षष्ठीविभक्तिः प्राप्नोति तत्रापि द्वितीयार्थम् इति कैश्चित् व्याख्यानं क्रियते। यत्र कृद्योगः तत्र कर्तृकर्मणोः कृति कर्तृकर्मणोः षष्ठीविषये द्वितीयार्थम् इति केषाञ्चित् व्याख्यानम्। यदि एवं व्याख्यायते तर्हि फलभेदः वर्तते आरम्भप्रत्याख्यानयोः। अतः यत् कैश्चिदुक्तं तत् नादर्तव्यम्। एवञ्च भाष्यमते ग्रामस्य गन्ता ग्रामं गन्ता प्राचीनोक्तरीत्या तत्र कृद्योगेऽपि द्वितीयार्थम् इति किल द्वितीयाग्रहणमिति व्याख्यातं गत्यर्थकर्मणि। एवञ्च तन्मते ग्रामस्य गन्ता कृद्योगे द्वितीया भवति ग्रामं गन्ता इति। भाष्यमते ग्रामस्य गन्ता इति षष्ठ्येव। अतः द्वितीयायाः यत् फलमुक्तं तत् नोचितं न सङ्गतम् इति। एवञ्च ग्रामाय याति सम्प्रदाने चतुर्थी विभक्तिः। कथं बोधः पूर्वं किमुक्तं तत्र कर्म गत्यर्थकर्मणि अतः चतुर्थ्याः अर्थः कर्मत्वशक्तिमान् इत्युक्तं। परन्तु सम्प्रदाने चतुर्थी
एवञ्च ग्रामसम्प्रदानक उत्तरदेशसंयोगानुकूलव्यापारविषयकः आरम्भः एवं रीत्या बोधः जायते। कथं करोति तत्रापि अतिप्रसङ्गः भवति किल सम्प्रदानत्वापत्तिः अर्थात् अनभिधानात् पूर्वमपि एतत् उपपादितं वर्तते। एवञ्च यानस्य सन्दर्शनादीनाञ्च यत्र भेदेन विवक्षा तत्र सम्प्रदानसंज्ञा, यत्र अभेदेन विवक्षा तदानीं ग्रामं याति इति। आरम्भणापेक्षया यानस्य कर्मत्वं न वर्तते, कदा अभेदपक्षे यानस्य कर्मत्वं न वर्तते। यदि यानस्य कर्मत्वं नास्ति कर्मणा यमभिप्रैति तत्र सम्प्रदानसंज्ञा न भवति इति अयं विशेषः। चेष्टायामनध्वनि तत्र स्त्रियं गच्छति अजां नयति तत्रापि तत्र अतिव्याप्तिः तत्रापि चतुर्थी विभक्तिः प्रसज्येत इत्युक्तौ तत्र किमुक्तम्? असम्प्राप्ते कर्मणि द्वितीया चतुर्थ्यौ भवतः इति वक्तव्यम् इति भाष्ये उक्तम्। असम्प्राप्ते कर्मणि, असम्प्राप्तं यद्वस्तु गमनेन सम्प्रेप्स्यते तस्मिन् कर्मणि द्वितीया चतुर्थ्यौ भवतः। इदानीं स्त्रियं गच्छति, स्त्री तु सम्प्राप्ता, अतः अत्र चतुर्थ्याः प्राप्तिः नास्ति। अजां नयति, अजायाः सम्प्रापणात् चतुर्थ्याः अप्राप्तिः, अथवा नयति गत्यर्थ एव न भवति इति समाधानान्तरम्। तादर्ध्ये चतुर्थी वाच्या इति उपपदविभक्तिविधायकं वार्तिकं। तादर्ध्ये, किं तत् तादर्ध्यं? तस्मै इदं तदर्थं, तच्छब्देन उपकार्यम्, इदं शब्देन तस्मै इदम्, इदं शब्देन उपकारकं, तदर्थस्य भावः तादर्ध्यं भावे शञ् प्रत्ययः। कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन, कृत्तद्धितसमासेभ्यः यः भावप्रत्ययः क्रियते ततः सम्बन्धः अभिधीयते। प्रकृते समासात् भावप्रत्ययः कृतः, तस्य उपकार्योपकारकभावरूपः सम्बन्धः अर्थः। चतुर्थी सम्प्रदाने इति सूत्रे भाष्ये चतुर्थी विधाने तादर्थ्ये उपसंख्यानं कर्तव्यम् इति भाष्यवार्तिकम्। तद्वार्तिकव्याख्यावसरे भाष्यकृत किमुक्तं? किमिदं तादर्थ्यं, तदर्थस्य भावः तादर्थ्यं, तदर्थः पुनः किम्? अनेनैव, अनेनैव यद्येवम् इतरेतराश्रयं भवति, निर्देशोत्तरकालं चतुर्थ्या भवितव्यं, चतुर्थ्याञ्च निर्देशः इति अनुपपत्तिः आशङ्किता। तत्र चतुर्थी विभक्तिः कथम् इति शङ्का कृता। अनेनैव इत्युक्तं, यद्येवम् इतरेतरात्र इतरेतराश्रयदोषः भवति, यद्येवम् इतरेतराश्रयदोषः भवति इति शङ्का कृता। तदुत्तरं किमुक्तम्? आचार्यप्रवृत्तिः ज्ञापयति अर्धशब्देन योगे चतुर्थी इति। यदयं चतुर्थी तदर्थार्थेति चतुर्थ्यन्तार्थस्य चतुर्थ्यन्तस्य अर्धशब्देन सह समासं शास्ति इति तत्र समाधानमुक्तम्। विप्राय ओदनः, अत्र तादर्ध्ये चतुर्थी, तादर्ध्यम् इत्युक्तौ पूर्वमुक्तम् उपकार्योपकारकभावः सम्बन्धः। ओदनस्य विप्रोपकारकत्वात् तादर्ध्ये चतुर्थी, विप्राय ओदनः
विप्रायदधि तत्र साक्षात् दध्नः ब्राह्मणोपकारकत्वं नास्ति, भोजनोपकारकत्वं वर्तते। अतः तत्र कथम् इत्युक्तौ उपकारकत्वं बहुधा वर्तते। कदाचित् साक्षात् उपकारकत्वं, कदाचित् परम्परया। साक्षादुपकारकत्वं योपायदारु प्रकृते ब्राह्मणाय दधि, तत्र ब्राह्मण भोजनोपकारकत्वेन परम्परया उपकारकत्वम्। अतः तादर्ध्ये चतुर्थी इति भट्टोजिदीक्षितेन उपपादितम्। विप्रायदधि तत्र कथं बोधः, विप्रकर्तृकभोजनोपकारके दध्नि विप्रोपकारकत्वम् आरोप्यते। अतः तादर्ध्ये चतुर्थी, पूर्वं प्राचीनमतं प्रदर्शितम्, इदानीं विप्रकर्तृकभोजनोपकारके दध्नि विप्रोपकारकत्वम् आरोप्यते, अतः तादर्ध्ये चतुर्थी। दधि भोजनपदार्थस्य ओदनादेः उपकरोति, भोजनञ्च विप्रकर्तृकम्, एवञ्च विप्रकर्तृकभोजनोपकारके दध्नि विप्रोपकारकत्वम् आरोप्यते, एवञ्च विप्रोपकार्योपकारकं दधि। एवं रीत्या शब्दबोधः जायते इति मञ्जूषा कृता प्रतिपादितम्। परम्परया उपकारकत्वम् आश्रितं दीक्षितेन आरोपः इति ग्रन्थकारः, इदमेव वैलक्षण्यम्। मुक्तये हरिं भजति तादर्ध्ये चतुर्थी इत्यस्य उदाहरणं भट्टोजिदीक्षितेन मुक्तये हरिं भजति इति दत्तं वर्तते। अत्र तादर्ध्ये चतुर्थी इति दीक्षितस्य आशयः, मुक्तिरूप उपकार्योपकारकं हरिकर्मकं भजनम् इति शब्दबोधः। अत्र विचारः क्रियते, चतुर्थीविधाने तादर्ध्ये उपसङ्ख्यानम् इति भाष्यवार्तिकं, तद्व्याख्याने कैयटेन किमुक्तं, तच्छब्देन तस्मै इदम् इति किल, तच्छब्देन कार्यं निर्दिश्यते तस्मै इदं तदर्थम् इति समासेन विशिष्टकार्यप्रयोजकं कारणम् अविधीयते, तदर्थः तदर्थं समासेन विशिष्टकार्यप्रयोजकं कारणमविधीयते। ब्राह्मणाय दधि दध्नः ब्राह्मणकारणत्वाभावेऽपि भोजनविशिष्टः ब्राह्मणः तत्र कार्यं भवति, अतः तादर्ध्ये चतुर्थी सिध्यति। तत्पुरुषस्य अन्तरङ्गत्वात् सः अर्थः यस्य इति बहुव्रीहिः अत्र नोच्यते, तदर्थस्य भावः तस्मै इदं तदर्थं, तदर्थस्य भावः तादर्थ्यम् इति कार्यकारणसम्बन्धः उच्यते। अर्थात् पूर्वं किमुक्तम्, उपकार्योपकारकभावः सम्बन्धः इत्युक्तम्। अत्र कैयटव्याख्यानेन कः अर्थः फलति, कार्यकारणभावः सम्बन्धः इति। एवञ्च एवं रीत्या उपकार्योपकारकभावः सम्बन्धः इति नागेशेन उक्तम्, कार्यकारणभावः सम्बन्धः फलति कैयटव्याख्यया। तद्व्याख्याने उद्योतकृता किमुक्तमिति एकवारं परिशीलयामः। विद्यमानमेव यत्किञ्चिदुपकारविशिष्टं कार्यमित्यर्थः, तेन घटाय दण्डः इत्यादि न इत्याहुः इति
ತೇನ ವ್ಯಾಖ್ಯಾತಂ. ಮುಕ್ತಯೇ ಹರಿಂ ಭಜತಿ ಇತ್ಯಾದೌ ಕ್ರಿಯಯಾಯಮಭಿಪ್ರೈತಿ ಇತಿ ಸಂಪ್ರದಾನೇ ಚತುರ್ಧಿ ಇತಿ ಗ್ರಂಥಕಾರಸ್ಯ ಆಶಯಃ. ಕುತಃ ಯತ್ಕಿಂಚಿದುಪಕಾರ ವಿಶಿಷ್ಟಂ ಕಾರ್ಯಂ ತತ್ರ ಕಿಮುಕ್ತಂ ಸಿದ್ಧಂ ವಸ್ತು. ಮುಕ್ತಿಸ್ತು ಸಿದ್ಧಂ ವಸ್ತು ನ ಭವತಿ. ಮುಕ್ತಿಸ್ತು ನ ಸಿದ್ಧಂ ವಸ್ತು ತಾದರ್ಜ್ಯ ಚತುರ್ಧಿ ನ ಪ್ರವರ್ತತೆ. ಕಿಂತು ಕ್ರಿಯಯಾಯಮಭಿಪ್ರೈತಿ ಇತಿ ಕಾರಕ ಚತುರ್ಥಿ. ದೀಕ್ಷಿತೇನ ಮುಕ್ತಯೇ ಹರಿಂ ಭಜತಿ ಇತಿ ಉದಾಹರಣಂ ತಾದರ್ಜ್ಯ ಚತುರ್ಧ್ಯಾಃ ದತ್ತಂ. ಪರಂತು ಅತ್ರ ಸಂಪ್ರದಾನ ಸಂಜ್ಞಾ ಕಾರಕ ಚತುರ್ಥಿ ಇತಿ ಮಂಜೂಷಾಕಾರಸ್ಯ ಆಶಯಃ. ಅಯಂ ವಿಷಯಃ ಅತ್ರ ಪ್ರತಿಪಾದಿತಃ. ಏವಂ ಅಧ್ಯಯನಾಯ ವಸತಿ ತತ್ರಾಪಿ ಏವಮೇವ. ಸಿದ್ಧವಸ್ತುಸ್ಥಲೇ ಏವ ಇಯಂ ತಾದರ್ಧ್ಯ ಚತುರ್ಥಿ ಇತಿ ಫಲಿತಂ. ತಾದರ್ಧ್ಯಂ ಕಾರ್ಯಕಾರಣ ಸಂಬಂಧಃ ಇತಿ ಕೈಯಟಃ. ಉಪಕಾರ್ಯೋಪಕಾರಕ ಭಾವಃ ಇತಿ ನಾಗೇಶಃ. ತಸ್ಮೈ ಇದಂ ತದರ್ಥಂ ಇತಿ ಇದಿ ಚತುರ್ಥೀ ಸಮಾಸಃ ತದಾನೀಂ ಅನ್ಯೋನ್ಯಾಶ್ರಯಃ ಪ್ರಸಜ್ಯತೆ. ಕಥಂ ಸತ್ಯಾಂ ಚತುರ್ಧ್ಯಾಂ ಸಮಾಸಃ. ಸತಿ ಸಮಾಸೇ ಚತುರ್ಧಿ ಇತಿ ತದನುವಾದೇನ ಚತುರ್ಧಿ ವಿಧಾನಂ. ಏವಂಚ ಅನ್ಯೋನ್ಯಾಶ್ರಯ ದೋಷಃ ಇತರೇತರಾಶ್ರಯ ದೋಷಃ ಪ್ರಸಜ್ಯತೆ ಕಿಲ ಇತಿ ಭಾಷ್ಯೇ ಪ್ರಶ್ನಃ ಕೃತಃ. ಕಿಮಿದಂ ತಾದರ್ಧ್ಯಮಿತಿ ತಾದರ್ಧ್ಯ ಶಬ್ದಃ ಕಥಂ ವ್ಯುತ್ಪನ್ನಃ ಇತಿ ಪ್ರಶ್ನಃ. ತದರ್ಧಸ್ಯ ಭಾವಃ ತಾದರ್ಧ್ಯಂ ತದರ್ಥಂ ಪುನಃ ಕಿಂ ಸರ್ವನಾಮ್ನಃ ಅಯಂ ಚತುರ್ಧ್ಯಂತಸ್ಯ ಅರ್ಧಶಬ್ದೇನ ಸಹ ಸಮಾಸಃ. ಕಥಂಚಾತ್ರ ಚತುರ್ಧಿ ಅನೇನೈವ ವಾರ್ತಿಕೇನ ಇತಿ ಶೇಷಃ. ಯದ್ಯೇವಂ ಇತರೇತರಾಶ್ರಯಂ ಭವತಿ. ಕಾ ಇತರೇತರಾಶ್ರಯತ. ಇತರೇತರಾಶ್ರಯ ದೋಷಃ ಇತ್ಯುಕ್ತಂ ಕಿಲ. ಇತರೇತರಾಶ್ರಯ ದೋಷಃ ನಾಮ ಪ್ರಕೃತೇ ಇತ್ಯುಕ್ತೌ ನಿರ್ದೇಶೋತ್ತರಕಾಲಂ ಚತುರ್ಧ್ಯಾ ಭವಿತವ್ಯಂ. ಚತುರ್ಧ್ಯಾಂಚ ನಿರ್ದೇಶಃ. ಇತರೇತರಾಶ್ರಯಾಣಿ ಚ ಕಾರ್ಯಾಣಿ ನ ಪ್ರಕಲ್ಪಂತೆ ಇತಿ ಆಕ್ಷೇಪಃ ಕೃತಃ ಭಾಷ್ಯೇ. ಅತ್ರ ಪೂರ್ವಂ ಬಹುವಾರಮುಕ್ತಂ ಶಬ್ದಾನಾಂ ವೈಯಾಕರಣಮತೆ ನಿತ್ಯತ್ವೇನ ಅಯಂ ದೋಷಃ ವಾರಯಿತುಂ ಶಕ್ಯತೆ. ತಥಾಪಿ ಪರಿಹಾರಾಂತರಂ ವರ್ತತೆ ಇತಿ ಧಿಯಾ ಅನ್ಯಃ ಉಪಾಯಃ ಉಚ್ಯತೆ. ಅರ್ಥಾತ್ ನಿತ್ಯಶಬ್ದವಾದೇ ಯಂ ದೋಷಃ ನಾಸ್ತಿ, ಕಾರ್ಯಶಬ್ದವಾದೇಪಿ ಪರಿಹಾರಃ ವಕ್ತವ್ಯಃ ಇತಿ ಧಿಯಾ ಭಾಷ್ಯೇ ಪರಿಹಾರಃ ಉಚ್ಯತೆ. ಕಥಮುಚ್ಯತೆ ತತ್ತರಿಹಿ ವಕ್ತವ್ಯಂ ಚತುರ್ಧಿ ವಿಧಾಯಕಂ ಅನ್ಯದ್ ವಚನಂ ವಕ್ತವ್ಯಂ ಇತ್ಯುಕ್ತೌ ತತ್ರ ವಚನಮಂತರೇಣೈವ ಚತುರ್ಧಿ ಸಾಧಯಿತುಂ ಶಕ್ಯತೆ. ಇತ್ಯಭಿಪ್ರಾಯೇಣ ಸಮಾದಧಾತಿ ಭಾಷ್ಯೇ ನ ವಕ್ತವ್ಯಂ ಆಚಾರ್ಯ ಪ್ರವೃತ್ತಿ ಜ್ಞಾಪಯತಿ ಭವತಿ ಅರ್ಧಶಬ್ದೇನ ಯೋಗೇ ಚತುರ್ಧಿ. ಅರ್ಧಶಬ್ದೇನ ಯೋಗೇ ಚತುರ್ಧಿ ಕುತಃ ಚತುರ್ಧಿ ತದರ್ಧಾರ್ಧ ಇತಿ ಸೂತ್ರೇಣ ಚತುರ್ಧ್ಯಂತಸ್ಯ ಅರ್ಧಶಬ್ದೇನ ಸಮಾಸಃ ವಿಧೀಯತೆ ತೇನ ಅತ್ರ ಚತುರ್ಧಿ ವಿಭಕ್ತಿ ಜ್ಞಾಪ್ಯತೆ ಇತಿ ಸಮಾಧಾನ ಮುಕ್ತಂ. ವಸ್ತುತಃ ಇತರೇತರಾಶ್ರಯತ್ವಮೇವ ನ ಇತ್ಯಾಶಯೇನ ಸಮಾಧೀಯತೆ. ನ ಖಲ್ವಪಿ ಅವಶ್ಯಂ ಚತುರ್ಧ್ಯಂತಸ್ಯೈವ ಅರ್ಧಶಬ್ದೇನ ಸಹ ಸಮಾಸೋ ಭವತಿ. ಪ್ರಕೃತೆ ತಾದರ್ಧ್ಯಂ ಇತ್ಯತ್ರ ಇತರೇತರಾಶ್ರಯ ದೋಷಃ ವಸ್ತುತಃ ನಾಸ್ತಿ, ಕಿಂತರಿಹಿ ಷಷ್ಟ್ಯಂತಸ್ಯಾಪಿ ಭವತಿ. ಯದಿ
चतुर्थी समासं विना अन्यः समासः न स्यात् तर्हि इतरेतराश्रयदोषः प्रसज्येत। अत्र षष्ठी समासोऽपि वक्तुं शक्यते। तादर्थ्यस्य सम्बन्धत्वेन यदा विवक्षा तदानीं तस्यायं षष्ठी विभक्तिः, षष्ठी तत्पुरुषसमासः, तस्यायं तदर्थः। अतः अत्र इतरेतराश्रयदोषः नास्ति। तादर्थ्येन यत्र बोधः तत्र चतुर्थी, यत्र सम्बन्धत्वेन विवक्षा तत्र षष्ठी विभक्तिः। षष्ठी समासोऽपि एतद्विषये नित्यसमासः। कथं? गुरोः इदं गुर्वर्थं। गुरोः अत्र अविग्रहः, अस्वपदविग्रहो वा नित्यसमासः। अतः षष्ठी समासोऽपि अत्र अस्मिन् सन्दर्भे नित्यसमासः। अत्र शङ्का जायते, यूपायदारु कार्यवाचकात् चतुर्थी विभक्तिः भवतु, उपकारवाचकात् हेतौ तृतीया कुतो न भवति? उपकारवाचकः शब्दः दारुशब्दः, दारुणा कुतो न भवति इति चेत् समाधानमुच्यते, तादर्थ्यस्य हेतुत्व अनुगतत्वेपि उपकारकस्य वस्तुनः हेतुत्व अव्यभिचारात् उपकारकं वस्तु सर्वदा हेतुरेव भवति, अतः ततः तृतीया विभक्तिः न भवति। कुण्डलाय हिरण्यं, विप्राय दधि, विप्राय ओदनः इत्यादिषु कार्यवाचकात् कुण्डलादि प्रातिपदिकात् उत्पद्यमानचतुर्थ्यैव कारणगतसम्बन्धस्य बोधनात् उक्तार्थानाम् अप्रयोगः। अतः अत्र कारणवाचकात् तृतीया विभक्तेः प्रसक्तिः नास्ति। विप्रायदधि कार्यवाचकात् उत्पद्यमानतादर्थ्यचतुर्थ्या विप्राय चतुर्थ्या हेतुहेतुमद्भावस्य उक्तत्वेन कारणवाचकात् पुनः अत्र हेतुतृतीयायाः आपत्तिः नास्ति इति पूर्वमुक्तम्। अत्र आक्षेपः क्रियते, कारणवाचकात् हेतौ तृतीयैव भवतु, तयैव सम्बन्धः अभिधीयते, अतः चतुर्थी मास्तु, विनिगमकं नास्ति। यूपाय तत्र चतुर्थी मास्तु, यूपः दारुणा तदेव भवतु इत्युक्तौ समाधीयते, तस्मै इदं तदर्थं, तच्छब्दः उपकार्यवाचि। अत्र विग्रहे इदं शब्दार्थः उपकारकम्, नित्यसमासत्वेन इदं शब्देन विग्रहः, एवञ्च अर्धशब्देन समासः क्रियते। कुतः? अविग्रहः, अस्वपदविग्रहो वा नित्यसमासः। एवञ्च विग्रहवाक्ये तस्मै इदम्, इदं शब्देन उपकारकमुच्यते, एवञ्च अर्धशब्दस्यापि उपकारकमेव अर्थः। तथा च उभयोः मध्ये समासघटक उत्तरपदरूप अर्धशब्दवाच्यस्य कारणरूपस्य प्रकृतकार्यनिर्वाहकतया बोधनीयत्वेन तस्य प्राधान्यम्। अतः तादर्थ्यशब्दघटक तच्छब्दबोध्ये गुणे, गुणः नाम अप्रधानम्, अप्रधाने उपकार्योपकारकभावः सम्बन्धः उद्भूततया भासते। उद्भूतत्वमेव तादर्थ्यचतुर्थ्युत्पत्तौ विनिगमकम्, यथा राज्ञः पुरुषः स्वस्वामिभावादिः उद्भूततया राज्ञिगुणे भासते। तद्वत् उद्भूततया अत्र भानात् चतुर्थ्याः गुणवाचकादेव प्रवृत्या
तयैव विशेष्यस्य उपकार संभवात् न ततः संबंधे तृतीया इति इतयेव हेतोः कारणवाचकात् चतुर्थ्यपि न इति फलितम्। इदञ्च मतम् आहुः इत्यादिना स्पष्टीकृतं मञ्जूषायाम्। एतावत्पर्यन्तं यदुक्तं तन्मतम्। आहुः इत्यनेन अस्वारस्यं प्रदर्शितम्। अस्वारस्यं वर्तते। तद्बीजं किम् इत्युक्तौ चतुर्थी विभक्त्या अभिधानेऽपि तिङादिभिः अनभिधानात् हेतौ तृतीया दुर्वारा। दारुणा इति प्रवर्तते प्राप्नोति, अतः तृतीया एवं वारणीया। कथं वारणीया इत्युक्तौ हेतुत्वेन इतरान्वये तृतीया विधीयते। प्रकृते एतदर्थस्य अन्यत्र हेतुत्वेन अनन्वयात् हेतौ तृतीयायाः प्राप्तिः नास्ति। उद्योतेऽपि अयं विषयः स्पष्टीकृतः। हेतुत्वेन इतरान्वये च तृतीया भवति। एतदर्थस्य क्वचिदर्थे तेन अन्वयाभावात् इति भावः। उद्योते नागेशः। तादर्थ्ये इत्यत्र अर्धशब्दः निवृत्तिवचनोऽपि उपान्वध्याङ्वसः इति सूत्रे भाष्ये वसेरस्यर्धस्य प्रतिषेधः इति वार्तिकव्याख्याने अर्धशब्दः निवृत्तवाचि इति एवं रीत्या व्याख्यातं वर्तते। तथा च निवर्च्यनिवर्तकभावोऽपि तादर्थ्यशब्देन गृह्यते। मशकेभ्यः धूमः इत्यादौ तादर्थ्यचतुर्थी इति तत्र निवृत्तिः अर्थः। निवर्च्यनिवर्तकभावः सम्बन्धः तत्र अर्थः। लक्ष्यानुरोधात् अपकार्य अपकारकभावोऽपि गृह्यते। तस्मिन् सम्बन्धेऽपि तादर्थ्यचतुर्थी प्रवर्तते। अत एव मृगेभ्यः वागुरा इत्यादिप्रयोगाः उपपद्यन्ते इति। केचित्तु सर्वत्रापि उपकार्योपकारकभावरूपमेव तादर्थ्यं ग्राह्यम्। मशकशब्दः तन्निवृत्तौ, मृगशब्दः तद्बन्धने च लाक्षणिकः इति एवं रीत्या व्याख्यानं कुर्वन्ति। वस्तुतस्तु अर्धशब्दस्य निवृत्तिपरत्वे मानं नास्ति। कयटव्याख्यापि न युक्ता इति मञ्जूषाकारस्य आशयः। शेखरे किमुक्तं भाष्ये अस्यर्धस्य न इत्युक्तम्। अस्यर्धस्य न मशकार्थो धूमः इतिवत् अशि निवृत्त्यर्थस्येति तदर्थ इत्युक्तम्। शाकपार्थिवादित्वात् निवृत्तिशब्दस्य लोपः इति तद्व्याख्यातारः। अत एव कैयटे क्वचित् शेतेरर्थः स्यर्थः न स्यर्थः अस्यर्थः इति व्याख्यानान्तरं दृश्यते। किञ्च अर्थशब्दस्य अपकारार्थकतायाः कुत्रापि अदृष्टत्वेन मृगेभ्यः वागुरा इत्यादीनां निर्वाहाय लक्षणं अवश्यम् अपेक्ष्यते। तेनैव मशकेभ्यः धूमः तत्रापि निर्वाहः भवति किम् अर्धजर्तीयेन। अत एव नागेशेन सर्वत्रापि उपकार्योपकारकभावः सम्बन्धः आश्रितः।
ಅತಯೇವ ನಾಗೇಶೇನ ಸರ್ವತ್ರಾಪಿ ಉಪಕಾರ್ಯೋಪಕಾರಕ ಭಾವಃ ಸಂಬಂಧ ಇತ್ಯೇವ ಉಕ್ತಮಿತಿ ಅಸ್ಮತ್ ಗುರುಚರಣೈಃ ತತ್ರ ತತ್ರ ವ್ಯಾಖ್ಯಾನ ಸಂದರ್ಭೇ ಪ್ರತಿಪಾದಿತಂ ವರ್ತತೆ ಏವಂಚ ತಾದರ್ಥ್ಯಂ ಉಪಕಾರ್ಯೋಪಕಾರಕ ಭಾವಃ ಸಂಬಂಧಃ ಅಯಂ ಮಂಜೂಷಾಕಾರಾಣಾಂ ಆಶಯಃ ಹೃದಯಂ ಇತಿ ಜ್ಞಾತವ್ಯಂ.